ॐ क्लीं ऋषिरुवाच पुराशुं हरिशुम्भाभ्यामसुराभ्यां शरीपतेः त्रैलोक्यज्ञभागाश्च ऋतामदबलाश्रयात् तावेव सूयतां तद्वदधिकारं तथैन्दवम् कौबेरमधयाम्यञ्च चक्राते वरुणस्य च तावेव पवनर्थिं च चक्रतुरवह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः ऋताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् तयास्माकं वरो दत्तो यथा तत्सु स्मृताखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणतामृत्यै सिद्ध्यै पूर्ण्यै नमो नमः नैररत्यै भूभृतालक्ष्म्यै शरवाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततन्तस्यै व्याप्यै देव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिलेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिरन्तुशापदः या साम्प्रतम् चोत्थकृत इत्युतापितैरस्माभिरीचा च सुरय नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवंस्तवाभियुक्तानाम् देवानाम् तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्यानृपनन्दन सा ब्रवीत्तान् सुरान् सुभ्रोर्भवद्भिस्तूयतेऽत्रका शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रम् ममैतत्क्रियते शुम्भदैति निराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्याम् विनिर्गतायाम् तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रजा ततोऽम्बिकाम् परौरूपम् बिभ्राणौ सुमनोहरम् ददर्शचण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टम् केन चिदुत्तमम् ज्ञायताम् काप्यसौ देवी गृह्यताम् चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैः श्रवाहयः विमानम् हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेदसोद्भुतम् निधिरेष महापदमः समानीतो धनेश्वरात् किञ्जलकिनीन्ददौ चाप्थिरमालाममलानपङ्कजाम् छत्रन्ते वारुणङ्गेः काञ्चनः सा वितिष्ठति तथायमुश्चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिता नाम शक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः बन्धिरपि ददौ तुभ्य मलिनिशौचे च वाससि एवम् दैत्ये निरत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भस्य तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेत् च वक्तव्या सागतवा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने ताम् च देवीम् ततः प्राह श्लक्ष्णम् मधुरया गिरा दूत उवाच देवि दैत्येश्वर शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जताखिल दैत्यादिः स यदाह शृणुष्वतत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वानुपाष्णामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नम् च हृतम् देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतमशवरत्नम् ममामरैः उच्चैश्रवससञ्ज्ञम् तत्प्रणिपत्यसमर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु उरगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वाम् देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छतो रत्नभुजो वयम् माम् वाम मानुजम् वापि निशुम्भमुरुविक्रमम्
भजत्वञ्चञ्जलापाङ्गिरत्नभूता शिवय्यतः परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा यजे दन्धार्यते जगत् देव्युवाच सत्यमुक्तम् त्वजानात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत् प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो माञ्जयति सङ्ग्रामे यो मे दरपुम् विपोहति यो मे प्रतिबलो लोके स मे भरता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः माञ्जित्वा किञ्चिरेणात्र पाणिम् गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयिवम् त्वम् देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवा न वैयुधि तिष्ठन्ति सम्मुखे देवि किम् पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्सुरु येषान्न संयुगे शुम्भादीनाम् कथम् तेषाम् स्त्री प्रयास्यसि सम्मुखम् सा त्वम् गच्छमयैवोक्ता पार्श्वौ शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतद्वदी शुम्भो निशुम्भश्चापि तादृशः किम् करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वम् गच्छमयोक्तम् ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तम् करोतु यत् श्रीमार्कण्डेयपुराणे देवी महात्म्ये पञ्चमः